त्वमसि वाक्यर्थः सत्यं प्रथमतः कानिचित् शब्दरूपाणि सन्दिह्यन्ते तत्र उपक्रमादिभिः इत्यस्य पङ्क्तौ दृश्यते अन्यत्र च दृश्यते अस्य विशिष्टः कः अर्थः उच्यते तत्र तावत् ग्रन्थकृता आदौ विश्वं सत्यं हरिः कर्ता जीवान्यः परमार्थतः इति प्रतिज्ञा कृता तत्र प्रथमसरेण विश्वसत्यत्वं सत्यभूतस्य विश्वस्य भगवत्कृतत्वञ्च भगवतः तत्कर्तृत्वञ्च प्रत्यपादि इदानीं जीवेभ्यः अन्यत्वं जीवानाञ्च परस्परं भेदः जीवेभ्यः भगवतश्च भेदः यः सत्यः पूर्वं प्रतिज्ञातः स प्रतिपादनीयः अस्मिन् सरे तत्र अद्वैतिनस्तावत् प्रत्यवतिष्ठन्ते कथं जीवेभ्यः भगवान् भिन्नः इति भवता उच्यते यस्मात् छान्दोग्योपनिषदि स्पष्टं श्रुतिर्वदति तत्त्वमसि इति तत्त्वमसि एवं वर्तते तत्र वाक्यस्य अनुपूर्वी स एषो अणिमा अयतदात्म्यं तत्सत्यं स आत्मा तत्त्वमसि श्वेतकेतो इति अत्र स्फुटं तत् पूर्वत्र प्रस्तुतम् ऐतदात्म्यं तत्सत्यं स आत्मा तत् त्वमसि श्वेतकेतो इति सत्यत्वेन आत्मत्वेन च यत् परतत्वं प्रस्तुतं तस्य त्वया अभेदः इति स्वपुत्रम् उद्दिश्य त्वं तदसि इति स्पष्टं पित्रा स्वपुत्रस्य ब्रह्माभेदः प्रतिपादित इति एतत् श्रुतिविरोधात् जीवब्रह्मणोः भेदः कथं प्रतिपाद्यते इति तैः आक्षेपे एभिरुच्यते श्रुत्यर्थनिर्णयस्तावत् षड्भिः क्रियते षड्भिः हेतुभिः उपक्रमेण उपसंहारेण अभ्यासेन अपूर्वतया अर्थवादेन उपपत्तिभिश्च प्रश्नः आसीत् अन्ते एतान् षट् प्रकारान् उपसंहरति सत्यम् उपक्रमोपसंहारौ अभ्यासः अपूर्वता फलम् अर्थवादः उपपत्तिश्च किं साधयन्ति ते षट् प्रकाराः यमर्थं साधयन्ति स एव श्रुतेः अर्थः वक्तव्यः न तु यः कश्चन तथा च उपक्रमे यो अर्थः दृश्यते यश्च अर्थः उपसंह्रियते यश्च उपक्रम्यते यश्च उपसंह्रियते यश्च अर्थः पुनः पुनः साभ्यासं निरूप्यते यस्य अर्थविशेषस्य फलं वर्तते न निष्फलं भवति यो अर्थः न निष्फलो भवति यश्च प्रशंस्यते अर्थः अर्थवादेन यश्च अर्थः प्रशंस्यते सः तस्य अर्थः इति मीमांसकानां प्रक्रिया तस्मात् अत्र तत्त्वमसि इति श्रुतेः भेदो वा अर्थः अभेदो वा अर्थः इति सन्दिह्यते एतन् निराकरणार्थम् उपक्रमो द्रष्टव्यः उपसंहारो द्रष्टव्यः अभ्यासः कस्मिन् विषये अर्थवादः कस्मिन् विषये फलं कुत्र अपूर्वता कुत्र इत्यादि द्रष्टव्यम् सत्यम् उपक्रमः प्रारम्भः नैव ग्रन्थप्रारम्भः ग्रन्थप्रकरणप्रारम्भे यो अर्थः उपक्रान्तः उपसंहारे च यो अर्थः उपसंह्रियते सत्यं ग्रन्थ अन्ते च यो अर्थः उपसंह्रियते उपसंहरिष्यते यश्च अर्थः उपसंक्राम्स्यते तेनैव अर्थेन तत्प्रकरणप्रतिपाद्येन भाव्यम् इति हेतोः एभिरुच्यते उपक्रमादिभिः उपदेशवाक्यस्य भेदपरत्वम् इति तत्र तावत् इदानीम् एवं प्रतिज्ञा क्रियते एभिः उपक्रमादिभिः षड्भिः तात्पर्यलिङ्गैः तात्पर्यलिङ्गानि इत्युच्यन्ते तानि लिङ्गं तात्पर्यनिर्णये इति येभिः तात्पर्यलिङ्गैः ग्रन्थतात्पर्य अवगमकैः इत्यर्थः ग्रन्थस्य कुत्र तात्पर्यम् इति ज्ञापकं लिङ्गम् इत्युच्यते लिङ्गैः तस्य वाक्यस्य यदि भेदपरत्वमेव ज्ञायते तर्हि तत्त्वमसि इति श्रुतिः अभेदं प्रतिपादयति इति गतं भवति तस्मात् इदानीम् उपक्रमादिभिः तस्य भेदपरत्वं साधयितुं शक्यते इति प्रतिज्ञा क्रियते एतच्च भगवतो वेदव्यासस्यापि वेदान्तसूत्रकर्तुः सम्मतं न हि केवलं स्वकपोलकल्पितम् अस्माभिरुत्प्रेक्ष्यते तत्त्वमसि इति श्रुतिः भेदपरा इति केवलं भेदवादिभिः अस्माभिः उत्प्रेक्ष्यते इति न भवता मन्तव्यं
यत् सम्प्रदायोऽपि एतादृशः भेदव्यपदेशात् पृथगुपदेशात् भेदव्यपदेशाच्च अन्यः इति बहुवारं भेदसूत्रं यत् प्रणिनाय भगवान् वेदव्यासः ब्रह्मसूत्रेषु। तर्हि एवं वक्तव्यं जीवब्रह्मणोः ऐक्यं तया श्रुत्या प्रतिपाद्यते इत्यत्र उपक्रमादि सहकारो नास्ति इत्येकः। अपरश्च जीवब्रह्मणोः ऐक्यं कथं सा श्रुतिः प्रतिपादयति? प्रतिपादने बीजं वक्तव्यं। यतः जीवः इति यः असर्वज्ञः, यः दुःखी, अहम् अल्पः दुःखी असर्वज्ञः इति यः प्रत्यक्षविषयः, सः त्वं शब्देन बोध्यते। श्वेतकेतोः पुत्रत्वेन जातः यः गुरुकुलादागतः 24 अल्पज्ञः अनधिगतब्रह्मतत्त्वः अहङ्कारी अनूचानमानी यो बालकः, सः त्वं शब्देन उच्यते, युष्मत् शब्देन त्वमिति पदेन उच्यते। तत् पदेन यत् एभिः दोषैः अतीतं शुद्धं ब्रह्म, तत् अतीतं सर्वज्ञं यत् जगतः मूलभूतं तत् उच्यते। अनयोः ऐक्यं तावत् भवतापि नाङ्गीक्रियते, विशिष्टयोः ऐक्यं भवतापि नाङ्गीक्रियते। अतः अद्वैतमते जहदजहल्लक्षणा इत्याश्रियते। तत्त्वमसि इत्यत्र जहदजहल्लक्षणा कञ्चनार्थं जहति, सापि अलङ्कारिकग्रन्थेषु अपैदीक्षितेषु दृश्यते। सत्यं, जहदजहल्लक्षणा अलङ्कारिकग्रन्थेषु दृश्यते। प्रथमतः वेदान्तिभिः अयं विचारः कृतः, तदनन्तरम् अलङ्कारिकैः वा अथवा वैपरीत्यम्? आलङ्कारिकैः वेदान्तिभिः उक्तैव जहदजहल्लक्षणा अलङ्कारिकैः स्वीकृता स्यादिति भाति। यतः आलङ्कारिकेषु पुरातनः नाम जहदजहल्लक्षणां यः उदाहरति, पुरातनः अलङ्कारिको नाम मम्मटभट्ट एव, नातः प्राचीनेषु ग्रन्थेषु जहदजहल्लक्षणा उल्लेखः स्यादिति भाति। तस्मात् मम्मटभट्टस्तु 1200-शतकीयः अर्वाचीनः। तस्मात् जहदजहल्लक्षणा पूर्वं वेदान्तिभिरेव अङ्गीकृता, ततः परं सा साहित्य आलङ्कारिकैरपि अङ्गीकृता स्यादिति भाति। भिन्ननामधेयेन ममतग्रन्थेषु तादृशी लक्षणा कथ्यते वा? ध्वनिग्रन्थेषु च तादृशी लक्षणा दृश्यते। तिरोभूत मुख्यार्थः गुणीभूतव्यङ्ग्ये इति तिरोभूतवाच्य ध्वनिः इति नैव, तदपि सत्यं। जहदजहल्लक्षणा इत्येव तैरपि व्यवह्रियते। अयमेव शब्दः, इदमेव नाम च तैः व्यवह्रियते, ध्वनिकार्यैरपि अङ्गीक्रियते मम्मट तत्र आनन्दवर्धनादिभिः। एवं साहित्यदर्पणकृता विश्वनाथेन च जहदजहल्लक्षणा स्वीकृतैव। तस्मात् तैः जहदजहल्लक्षणा क्रियते इत्युच्यते। तस्मात् यथा श्रुतं तत्त्वमसि इति वाक्यस्य यो अर्थः तद् अद्वैतमिति तैरपि न वक्तुं शक्यते। यतः तत्पदस्य सर्वज्ञत्वादिविशिष्टं जगत्कर्तृत्वादिविशिष्टं ब्रह्मतत्पदार्थः श्वेतकेतोः पुत्रः 24 अल्पज्ञः अनूचानमानी कश्चन बालः त्वं पदार्थः। तस्मात् तयोः ऐक्यं प्रत्यक्षादिविरुद्धमिति हेतोः तयोः ऐक्यं न सम्भाव्यते। तस्मात् तत्र जहदजहल्लक्षणया विरुद्धभागत्यागेन विरुद्धो यो अंशः धर्मः त्वं पदार्थे यः अल्पज्ञत्वादिः तत्पदार्थे यः सर्वज्ञत्वादिश्च यो विरुद्धः धर्मः तं विरुद्धं धर्मं जहति। यः अविरुद्धः धर्मी उभयोः प्रतीयते चेतना चैतन्यं ताम् अजहति। इयं लक्षणातयोः अभेदं प्रतिपादयति इति जहदजहल्लक्षणया अभेदः इति वक्तव्यं। न चेत् तत् त्वम् इति विरुद्धधर्माक्रान्तयोः अभेदं प्रतिपादयिदं वाक्यं जरद्गवादिवाक्यवदिति दृष्टान्तः तैः उच्यते। दृष्टान्तत्वेन अर्थशून्यं वाक्यमित्यर्थः।
जरद्गववाक्यमिति जरद्गवः कम्बलपादुकाभ्यां द्वारिस्थितो गायति भद्रकाणी इत्येवं तत्र परस्परम् जरद्गवः कम्बलं कथं धत्ते पादुकां कथं वहति एवम् अर्थशून्यम् अर्थबोधकमेव न परस्परं विरुद्धार्थप्रतिपादकं यद्वाक्यं तद्वत् इदं वाक्यम् अर्थशून्यं विरुद्धार्थप्रतिपादकं च स्यात् तस्मात् लक्षणा आश्रयणीया लक्षणामपि आश्रित्य प्रकरणविरुद्धम् उपसंहारादिविरुद्धम् ऐक्यं किमर्थम् अर्थः इति भवद्भिः अङ्गीक्रियते इति ग्रन्थकारेण सः पक्षे एव निरस्यते। तत्र अन्यश्च जहदजहल्लक्षणाकरणमपि असङ्गतम्। इदानीं तावत् जहदजहल्लक्षणारीत्या सः अर्थः सम्भाव्यता इत्युक्तं सोऽपि न युज्यते विचार्यमाणे सति लक्षणयापि जीवब्रह्मणोः ऐक्यं सा श्रुतिः प्रतिपादयति इति वक्तुं वस्तुतः न सम्भवति। यतः विरुद्धधर्मत्यागेन लक्षणा इति किल अर्थः जहदजहल्लक्षणा इत्यस्य विरुद्धधर्मत्यागेन लक्षणा इति। तत्र विरुद्धधर्मत्यागो नाम को अर्थः विरुद्धौ धर्मौ यद्यपि वर्तेते परन्तु ते तौ न विवक्ष्येते इति वा अस्माकं विवक्षा नास्ति धर्मविवक्षा नास्ति विरुद्धौ धर्मौ स्तः अस्माभिर्न विवक्ष्येते इत्यभिप्रायेण विरुद्धधर्मत्यागेन लक्षणा क्रियते वा अथवा विरुद्धौ धर्मौ स्तः इदानीं स्तः परन्तु धर्मः न नित्यः भगवती सर्वज्ञत्वादिः जीवे अल्पज्ञत्वादिश्च तात्कालिकः अयं विरुद्धधर्मः नश्यति कालान्तरे यदा अयं विरोधः नश्यति तदा ऐक्यं सञ्जायते इति अनित्यत्वेन अनयोः विरुद्धधर्मयोः अनित्यत्वेन धर्मनाशानन्तरम् ऐक्यं युज्यते इत्युच्यते वा यद्यपि विद्यते तथापि न विवक्ष्यते इति विवक्षाभावेन ऐक्यम् उच्यते वा भवद्भिः अथवा इदानीमपि नास्ति यद् प्रतीयते तन्मिथ्या इति कारणेन ऐक्यं विवक्ष्यते वा इति त्रेधा तावत् लक्षणा कर्तुं शक्यते। अद्ये लक्षणम् आश्रियते विवक्षाभावमात्रेण विवक्षायाः अभावः सत्यं विवक्षायाः अभावः न तु तत्र अकारः तिरोभावति विवक्षा अभाव विवक्षा अभावमात्रेण विवक्षा भावः इति न विवक्षा अभावः इति सुष्ठुप्रयोगः अविवक्षभावः वा नैव अविवक्षाभावः इति अविवक्षभावः अविवक्षा सद्भावः सत्यम् अविवक्षा नैव न इदमेव सम्यक् विवक्षा अभावः अविवक्षाभावो नाम तत्र भावशब्दस्य अनपेक्षते एव अविवक्षा इति पर्याप्तं विवक्षा अभावो नाम अविवक्षा तावदेव अलम् अविवक्षा मात्रेण अथवा विवक्षा अभावमात्रेण अविवक्षा अविवक्षा चेदस्ति एतावता ऐक्यं न सम्भवति अविवक्षया ऐक्यं न सम्भवति विरुद्धौ धर्मौ स्तः परन्तु अस्माकं तत्र विवक्षा नास्ति भवतां विवक्षा मास्तु परन्तु विरुद्धो धर्मः अस्ति एव एतावता विरुद्धधर्महानं न भवति विरुद्धधर्मः नापगच्छति धर्मिणः सकाशात् तस्मात् सत्यम् आसक्तिः वस्तुन व्यत्यस्यति आसक्तिव्यत्यासेन वस्तुन व्यत्यस्यति तस्मात् वस्तुनः स्वरूपं विद्यते एव तत्र दृष्टान्तः अपि दीयेत भूमिः वर्तते स्थिरा जलं स्यन्दनयोग्यं जलं स्यन्दते भूमिर्न स्यन्दते तयोः विरुद्धधर्माक्रान्तत्वं दृश्यते परन्तु स्यन्दनम् अस्यन्दनं च यत् एतद् अविवक्षया मम विवक्षा नास्ति भूमिः स्यन्दते वा न वा जलं स्यन्दते वा न वा इत्यत्र मम विवक्षा नास्ति इत्येतावता भूमिजलयोः किम् ऐक्यं वक्तुं शक्येत तस्मात् विवक्षाभावः ऐक्यस्य हेतुर्न भवति वस्तुस्वरूपनिर्धारणस्य हेतुर्न भवति तर्हि अनित्यम् इति वक्तव्यम् भगवती सर्वज्ञत्वम् इदानीं वर्तते त्वयि अल्पज्ञत्वं च वर्तते इदम् अपगच्छति तदनन्तरम् अपगच्छति तदनन्तरम् उभयोः विरुद्धधर्म अपगमे सति ऐक्यं भवति इति उत्तरकाले ऐक्यं भवति तर्हि उत्तरकालनिर्देशः कर्तव्यः तत्त्वम् असीति न किन्तु इदानीं तत्त्वं नासि उत्तरत्र तत्त्वं भविष्यसि इति वक्तव्यं एवञ्चेत् अनित्यत्वे धर्मयोः धर्म अपगमानन्तरं त्वं तद् भविष्यसि नेदानीमसि
इति भविष्यत्कालप्रयोगः स्यात् न लट् अत्र तु असि इति लट् प्रयुज्यते तेन ज्ञायते नानित्यमेतदिति इदानीं मिथ्या सत्यम् इदानीं विरुद्धधर्मः दृश्यते यः दृश्यते स मिथ्या इति हेतोः तन्निराकरणपूर्वकम् अभेदः प्रतिपाद्यते इति चेत् तदपि न सेत्स्यति यतः नित्यत्वञ्च सत्यत्वञ्च धर्माणां श्रुतिषु श्रूयते नित्यज्ञानः नित्यबलः इति परा अस्य शक्तिः विविधैव श्रूयते स्वाभाविकी ज्ञानबलक्रिया च इति श्वेताश्वतरोपनिषदि श्रूयते परा अस्य शक्तिः स्वाभाविकी न हि कदाचित् आगच्छति कदाचित् अपगच्छति न हि असत्या नापि तात्कालिकी किन्तु स्वाभाविकी नित्या सत्या च अस्य शक्तिः ज्ञानं बलं क्रिया च तादृशी इति श्रुतिषु श्रूयते तस्मात् भगवतः धर्मः मिथ्या इत्यपि न वक्तुं शक्यते अनित्यः इत्यपि वक्तुं न शक्यते तर्हि विवक्षा नास्ति इति वक्तव्यं तावता वस्तुस्वरूपं न व्यत्यस्यति इति केनापि हेतुना जहदजहल्लक्षणापि अत्र न युक्ता तस्मात् ऐक्यम् एतत् श्रुत्यर्थः इति वक्तुं न शक्यते अलङ्कारिकग्रन्थेषु लक्षणायाः त्रैविध्यम् उच्यते जह लक्षण अजह लक्षण च जह अजह लक्षण च सत्यम् अस्य तत्र किं वैशिष्ट्यं किमर्थम् एतत् तादृशी लक्षणा तत्र अश्रूयते अन्ये तु न अश्रूयते नैव अत्र तत्त्वमसि श्रुतौ जहल्लक्षणा नैव कर्तुं शक्यते जहल्लक्षणायां यः वाच्यः अर्थः सः सम्पूर्णं जह्यते उदाहरणं गङ्गायां घोषः गङ्गायां घोषः इत्यत्र सप्तम्यर्थः तीरं नैव तत् वैयाकरणानां मते तथा स्यात् अलङ्कारिकाणां मते वेदान्तिनां च मते गङ्गायाम् इत्यत्र गङ्गाशब्दः बाध्यते गङ्गायां जले घोषः गृहं न सम्भवति इत्येव हेतोः बाधितार्थत्वात् वाच्यार्थः त्यज्यते जह्यते ततः परं गङ्गाशब्दस्य तीरम् अर्थः इत्युच्यते सत्यं गङ्गातीरे इति परन्तु गङ्गाशब्दस्य प्रवाहः अर्थः जलम् अर्थः जलम् इत्यर्थः समग्रतया त्यज्यते जलस्य तीरम् इत्यर्थः क्रियते तस्मात् सा जहल्लक्षणा इत्युच्यते न तु अध्याहारं सा तु जहल्लक्षणा इति यतः वाच्यार्थः जह्यते वाच्यार्थं हित्वैव लक्षणा क्रियते अत्र तु वाच्यार्थः कस्मिंश्चन अंशे जह्यते कस्मिंश्चन अंशे स्वीक्रियते तस्मात् जहती च अजहती च लक्षणा विशेषणांशं जहति विशेष्यांशम् अजहती लक्षणा इति इयम् अजहल्लक्षणा इत्यत्र काकेभ्यः दधिरक्ष्यताम् इत्युच्यते काकेभ्यः दधि बहिः निक्षिप्तं केनचित् अनावृते प्रदेशे तत्र काकाः आगच्छेयुः दधि भक्षयेयुः तस्मात् कश्चन बालः तत्र स्थापितः तन्निकटे वदति वृद्धः अयि बाल काकेभ्यः इदं दधि रक्ष्यताम् इति काकेभ्यः दधि रक्ष्यताम् इति तेन कश्चन तदनन्तरं स गच्छति वृद्धः गतः कश्चन श्वा आगतः शुना आगतेन दधिभक्षितं तदानीं बालः आलोचयति काकेभ्यः दधिरक्षितामित्युक्तं श्वभिः दधिरक्षितामिति नोक्तमिति यदि सः तूष्णीं तिष्ठति वृद्धः आगत्य ताडयति मया उक्तं किल दधिरक्षितामिति किमिति न रक्षितम् इति तत्र काकेभ्यः इत्यस्य ये दध्युपघातकाः काकादयः काकश्च गृह्यते काकम् अर्थं काकादिभिः इत्यर्थः तत्र काकम् अर्थम् अजहत् अर्थान्तरं परिगृह्णाति काकः अपि तत्र विवक्षितः काकवत् ये दध्युपघातकाः श्वादयः ते सर्वे काकशब्देन गृह्यन्ते तथा च इयम् अजहल्लक्षणा वाच्यमर्थं काकम् अजहति अन्यानपि अर्थान् स्वीकरोति क्वचित् वाच्यमर्थं जहति क्वचित् अजहति क्वचित् जहति अजहति च लक्षणा भवति इति तस्मात् लक्षणात्रैविध्यम् उत्तमम् अलङ्कारिकमध्ये जह लक्षणायां किम् उदाहरणम् अलङ्कारिकमते उदाहरणम् ध्वनिग्रन्थेषु द्वैविध्यमेव लक्षणायाः श्रूयते इति सामान्यतः
सर्वैरपि द्वैविध्यं प्रचुरतया आश्रियते परन्तु अयं प्रकारः नवीनैः नवीनैः अर्वाचीनैः न केवलम् अर्वाचीनैः द्वैतिभिः नाङ्गीक्रियते जहदजह लक्षणा सामान्यतया द्वैतिभिरपि नाङ्गीक्रियते विशिष्य अद्वैतिभिः मुच्यते परन्तु अलङ्कारग्रन्थेषु जहदजह लक्षणायाः उल्लेखः वर्तते को दृष्टान्तः स्यादिति मृग्यम् अपयदीक्षितः यतः अद्वैती स्वयं शाङ्करः तस्मात् अलङ्कारग्रन्थेषु तत् उपनिवेशयति वस्तुतस्तु मूलतः अलङ्कारिकाणां नायं पन्थाः तत्र दृष्टान्तः कस्यादिति मृग्यं न स्मरामि इदानीं परन्तु जहत् अजहत् लक्षणयोः दृष्टान्तस्तु प्रसिद्धः स्फुटश्च अत्र समयः